श्री गायत्री कवचम् श्री गणेशाय नमः। याज्ञवल्क्य उवाच स्वामिन् सर्वजगन्नाथ संशयोऽस्ति महान् मम चतुष्षष्टिकलानां च पातकानां च तद्वद मुच्यते केन पुण्येन ब्रह्मरूपं कथं भवेत् देहं च देवतारूपं मन्त्ररूपं विशेषतः क्रमतः श्रोतुमिच्छामि कवचं विधिपूर्वकं। ब्रह्मोवाच गायत्र्याः कवचस्यास्य ब्रह्मा विष्णुः शिवो ऋषिः ऋग्यजुः सामाथर्वाणि छन्दांसि परिकीर्तिताः परब्रह्मस्वरूपा सा गायत्री देवता स्मृता। रक्षाहीनं तु यस्थानं कवचेन विना कृतं सर्वं सर्वत्र संरक्षेत् सर्वाङ्गं भुवनेश्वरी बीजं भर्गस्य युक्तिश्च धियः कीलकमेव च पुरुषार्थ विनियोगो यो नश्च परिकीर्तिताः ऋषि मूर्धनि निषेधपूर्वं मुखे छन्द उदीरितं देवतामृति विन्यस्य गुह्ये बीजं नियोजयेत् शक्तिं विन्यस्य पदयोनोर्नाभौ तु कीलकं न्यसेत् द्वात्रिंशतो महाविद्याः साङ्ख्यायन सगोत्रजाः 12 लक्ष संयुक्ता विनियोगः पृथक् पृथक् एवं न्यासविधिः कृत्वा कराङ्गं विधिपूर्वकम् व्यारिति त्रयमुच्चार्य यनुलोम विलोमताः चतुरक्षर संयुक्तं कराङ्गन्यासा समाचरेत् आवाहनादिभेदं च दशमुद्रः प्रदर्शयेत् सा पातु वरदा देवी अङ्गप्रत्यङ्गसङ्गमे ध्यानं मुद्रां नमस्कारं गुरुमन्त्रं तथैव च संयोगात्मसिद्धिं च षड्विधं किं विचारयेत्। ओम अस्य श्री गायत्री कवचस्य ब्रह्म विष्णु रुद्रारिषयाः ऋग्यजुः सामाथर्वाणि छन्दांसि परब्रह्म स्वरूपिणी गायत्री देवता भूर्बीजं भुवः शक्तिः स्वाहा कीलकं श्री गायत्री प्रीत्यर्थे जपे विनियोगः। ओम भूर्भुवः स्वः तत्सवितुर्वरेण्याय नमः। ओम भूर्भुवः स्वः वरेण्यमिति शिरसे स्वाहा। ओम भूर्भुवः स्वाहा भर्गो देवस्येति शिखायै वषट्। ओम भूर्भुवः स्वाहा धीमहीति कवचाय हुम्। ओम भूर्भुवः स्वाहा धियो यो नः इति नेत्रत्रयाय वषट्। ओम भूर्भुवः स्वाहा प्रचोदयादिति अस्त्राय फट्। वर्णास्त्रां कुण्डिका हस्तां शुद्ध निर्मल ज्योतिषीं सर्वतत्त्वमयीं वन्दे गायत्रीं वेदमातरम्। अथ ध्यानम् मुक्ता वेद्रुमहे मनीलध्वलच्छायैर्मुखैस्त्रीक्षणैर्युक्ता मिन्दुनिबद्धरत्नमुकुटां तत्त्वार्थवर्णात्मिकां गायत्रीं वरदाभयाङ्कुशकशां शूलं कपालं गुणं शङ्खं चक्रमथारविन्दयुगलं हस्तैर्वहन्तीं भजे। ओम गायत्री पूर्वतः पातु सावित्री पातु दक्षिणे ब्रह्म विद्या च मे पश्चात् उत्तरे माम सरस्वती पावकी मे दिशं रक्षेत् पावकोज्ज्वलशालिनी यातु धानीं दिशं रक्षेत् यातु धानगणार्दिनी पावमाने दिशं रक्षेत् पवमान विलासिनी दिशं रौद्रीमवतु मे रुद्राणि रुद्ररूपिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् दस्ताद् वैष्णवी तथा एवं 10 दिशो रक्षेत् सर्वतो भुवनेश्वरी ब्रह्मास्त्र स्मरणादेव वाचां सिद्धिः प्रजायते ब्रह्मदण्डस्य मे पातु सर्वशस्त्रास्त्रभक्षक ब्रह्मशीर्षस्तथा पातु शत्रूणां वधकारकः सप्तव्याहृतयः पान्तु सर्वदा बिन्दुसंयुताः वेदमाता च मां पातु सरहस्या सदैवता देवी सूक्तं सदा पातु सहस्राक्षर देवता चतुष्षष्टिकला विद्या दिव्याद्या पातु देवता बीजशक्तिश्च मे पातु विक्रम देवता तत्पदं पातु मे पादौ जङ्गे मे सवितुः पदं वरेण्यं कटिदेशं तु नाभिं भर्गस्तथैव च देवस्य मे तु हृदयं धीमहीति गलं तथा धियो मे पातु जिह्वायां यः पदं पातु लोचने ललाटे नः पदं पातु मूर्धानं मे प्रचोदयात् तद्वर्णः पातु मूर्धानं सकारः पातु बालकम् चक्षुषी मे विकारस्तु श्रोतं रक्षेत्तु कारकः नासापुटेर्वकारो मे रेकारस्तु कपोलयोः निकारस्त्वधरोष्ठे च यकारस्तूर्ध्व ओष्ठके आत्यामध्ये भकारस्तु गोकारस्तु कपोलयोः देकारः कण्ठदेशे च बकारः स्कन्धदेशयोः शकारो दक्षिणं हस्तं धीकारो वामहस्तकं मकारो हृदयं रक्षेत् धीकारो जठरं तथा धिकारो नाभिदेशं तु योकारस्तु कटिद्वयं गुह्यं रक्षतु योकार उरुमेनः पदाक्षरम्
प्रकारो जानुनि रक्षेत् चोकारो जङ्गदेशयोः दकारो गुल्भदेशं तु यात्कारं पादयुग्मकं जातवेदीति गायत्री त्र्यम्बकेति दशाक्षरा सर्वतः सर्वदा पातु आपो ज्योतीति षोडशी इदं तु कवचं दिव्यं बाधाशतविनाशकम् चतुष्षष्ठी कला विद्या सकलैश्वर्य सिद्धिदं जपारंभे च हृदयं जपान्ते कवचं पठेत् स्त्री गोब्राह्मण मित्रादि द्रोहाद्याखिल पातकैः मुच्यते सर्वपापेभ्यः परं ब्रह्मादिगच्छति पुष्पाञ्जलिं च गायत्र्या मूलेनैव पठेत् सकृत् शतसाहस्रवर्षाणां पूजायाः फलमाप्नुयात् भूर्जपत्रे लिखित्वैतत् स्वकण्ठे धारयेद्यदि शिखायां दक्षिणे बाहौ कण्ठे वा धारयेत् बुधः त्रैलोक्यं क्षोभयेत् सर्वं त्रैलोक्यं दहति क्षणात् पुत्रवान् धनवान् श्रीमान् नानाविद्यानिधिर्भवेत् ब्रह्मास्त्रादीनि सर्वाणि तदङ्गस्पर्शनात् ततः भवन्ति तस्य तुच्छन्नेक्यमन्यत् कथयामि ते अभिमन्त्रित गायत्री कवचं मानसं पठेत् तज्जलं पिबतो नित्यं पुरस्सर्या फलं लभेत् लघु सामान्यकं मन्त्रं महामन्त्रं तथैव च यो वेति धारणां युञ्जन् जीवनमुक्तः स उच्यते सप्ताव्यारिति विप्रेन्द्र सप्तावस्तः प्रकीर्तिताः सप्तजीवशता नित्यं व्यारिति अग्निरूपिणी प्रणवे नित्ययुक्तस्य व्यारितिषु च सप्तसु सर्वेषामेव पापानां शङ्करे समुपस्थिते शतं सहस्रमभ्यर्च गायत्री पावनं महत् दशशतमष्टोत्तरशतं गायत्री पावनं महत् भक्तियुक्तो भवेद् विप्रः संध्या कर्म समाचरेत् काले काले प्रकर्तव्यं सिद्धिर्भवति नान्यथा प्रणवं पूर्वमुद्धृत्य भूर्भुवस्वस्तथैव च तूर्यं सहैव गायत्री जप एव मुदारितं तुरीयपादमुत्सृज्य गायत्रीं च जपेद्विजाः स मूढो नरकं याति कारसूत्रमधोगतिः मन्त्रादो जननं प्रोक्तं मन्त्रान्ते मृतसूत्रकम् उभयोर्दोष निर्मुक्तं गायत्री सफला भवेत् मन्त्रादो पाशबीजं च मन्त्रान्ते कुशबीजकम् मन्त्रमध्ये तु या माया गायत्री सफला भवेत् वाचिकस्त्वहमेव स्यात् उपांशोशतमुच्यते सहस्रं मानसं प्रोक्तं त्रिविधं जपलक्षणम् अक्षमालां च मुद्रां च गुरोरपि न दर्शयेत् जपं चाक्षशुरूपेणा नामिका मध्यपर्वणि अनामा मध्यया हीना कनिष्ठादिक्रमेण तु तर्जनीमूलपर्यन्तं गायत्री जपलक्षणम् पर्वभिस्तु जपेदेव मन्यत्र नियमः स्मृतः गायत्री वेदमूलत्वात् वेदः पर्वसु गीयते दशभिर्जन्म जनितं सतेनैव पुरा कृतं त्रियुगं तु सहस्राणि गायत्री हन्ति किल्बिषम् प्रातः काले यु कर्तव्यं सिद्धिं विप्रो य इच्छति नादालये समाधिश्च सन्ध्यायां समुपासति अंगुलेग्रेण यज्जप्तं मेरुलङ्घने असंख्येया च यज्जप्तं तज्जप्तं निष्फलं भवेत् विना वस्त्रं प्रकुर्वीत गायत्री निष्फला भवेत् वस्त्रपुच्छं न जानाति वृथा तस्य परिश्रमाः गायत्रीं तु परित्यज्य अन्यमन्त्रमुपासते सिद्धानं च परित्यज्य भिक्षामटति दुर्मतिः ऋषिश्छन्दो देवताख्या बीजं शक्तिश्च कीलकं नियोगं न च जानाति गायत्री निष्फला भवेत् वर्णमुद्रा ध्यानपद मावाहन विसर्जनं दीपं चक्रं न जानाति गायत्री निष्फला भवेत् शक्तिर्न्यासस्तथा स्थानं मन्त्र संबोधनं परं त्रिविधं यो न जानाति गायत्री तस्य निष्फला पंचोपचारकांश्चैव होमद्रव्यं तथैव च पंचांगं च विना नित्यं गायत्री निष्फला भवेत् मंत्रसिद्धिर्भवे जातो विश्वामित्रेण भाषितं व्यासोवाच स्मृतिर्जीवा स्तुता देवी तपस्मृतौ सहस्रजप्ता सा देवी उपपातकनाशिनी लक्षजापे तथा दच्च महापातकनाशिनी कोटिजापेन राजेन्द्र यदि गच्छति तदाप्नुयात् न देयं परिशिष्येभ्यो अभक्तेभ्यो विशेषतः शिष्येभ्यो भक्तियुक्तेभ्यो अन्यथा मृत्युमाप्नुयात् इति श्रीमद्वसिष्ठ संहितोक्तं गायत्री कवचं सम्पूर्णम्।